नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तत्विश्वमुपजीवति पतिं विश्वस्याग्नेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः सर्वं दृश्यते श्रूयते विवा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भवं पद्मघोषप्रतीकाशकं हृदयं चाभ्यतोपकम् अतो नित्याभितस्यां तेनाभ्यामपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तलं भक्त्याघोषसन्निभम् तस्यान्ते सुहृदकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महागन्धिर्विश्वार्तिर्विश्वतोमुखः सोऽग्रभुद्विवदन्तिस्तन्नाहारवज्रकविः तिर्यगोर्कमलस्यायैरस्मयस्तस्य संसदा सन्तापयतिस्त्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्धा विवस्थितः नीलतो एकमध्यस्थां सिद्धिल्लेके भास्कराट् नीवारशोकवर्धन्वी पीठापा स्मत्यरोपमा तस्याशिखाया मध्ये परमात्मा विवस्थितः सब्रह्मश्रीवत्सः निश्चेन्द्रस्तोऽक्षरः परमस्वराट् पृथगं सत्यं परं ब्रह्म